श्री असितकृतं शिवस्तोत्रम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण। मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सिताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सिताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सिताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सिताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ। ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक। गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक। गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च। पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेशकारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक। गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेशकारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक। गुडीशगुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च। योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डन। मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कलयतां कालकालेश कारण। कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक। गुडीश गुडिनां बीज गुडिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावनतत्परः। ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत्। वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं। भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। इति श्रीब्रह्मवैवर्तमहापुराणे श्रीकृष्णजन्मखण्डे असितकृतं शिवस्तोत्रं सम्पूर्णम्।